अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमबंगाल विधानसभा निर्वाचनस्य प्रथमे चरणे 45,100 आसनेषु समाचर्येत अद्य मतदानम्। 16 जनपदेषु 67,100 महिलाः समेत्य आहत्य 8,70,400 प्रत्याशिनः सन्ति निर्वाचन प्रांगणे। तावत् सुरक्षायाः व्यापकाः प्रबन्धाः सन्ति तत्र उपकल्पिताः। तमिलनाडु राज्ये सकलेषु अपि 34,200 विधानसभासनेषु अपि अद्यैव समाचरितं स्यात् मतदानम्। 73,05,कोटितः अपि अधिकं मतदातारः 23,400 प्रत्याशिनां कुर्युः राजनीतिक भविष्यस्य निर्धारणम्। पश्चिमबंगाले विधानसभायाः द्वितीयचरणाय निर्वाचनप्रचारः चरमं स्पृशति। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुर्यात् राज्ये प्रचारयात्राम्। तावत् टीएमसी कांग्रेस दले समेत्य वामपन्थीदलैः अपि क्रियते यथाशक्ति तत्र निर्वाचनप्रचारः। पश्चिम एशिया क्षेत्रे प्रवर्तमाने संघर्षमध्ये संयुक्त राज्य अमेरिका देशः कथितवान् संघर्षविरामम् अभिलक्ष्य न कथमपि समयसीमा निर्धारितं गता। तत्रैव ईरान देशः कथितवान् वयं निजहितानां रक्षणं कथं कर्तव्यम् इति जानीमः। उत्तर प्रदेश, बिहार, झारखंड, मध्य प्रदेश राज्येषु अद्य निदाघलहर्याः संभावना। ऋतुविज्ञान विभागेन कथितं दिल्ली, हरियाणा, चंडीगढ़, ओडिशा स्थलेषु आगामि कतिपय दिनानि यावत् शीतसमन्विता भविष्यति रात्रिः। क्रीडावार्तायां कनिष्ठवर्गीय लक्ष्यवेध विश्वचषक प्रतियोगितायां भारतस्य अद्भुतं प्रदर्शनं प्रवर्तमानम्। प्रतियोगितायाः द्वितीये दिने 3 रजतपदकानि अथ 1 कांस्यपदकं समेत्य भारतेन विजितानि 4 पदकानि। पदकतालिकायां तावत् साम्प्रतमपि भारतं यथावस्थं विराजते तृतीये क्रमे। साम्प्रतं वार्ताः विस्तरेण। पश्चिम बंगाल विधानसभा निर्वाचनस्य प्रथमे चरणे 52,100 आसनेषु समाचर्येत अद्य मतदानम्। तत्र 16 जनपदेषु 67,100 महिलाः समेत्य आहत्य 8,70,400 प्रत्याशिनः निर्वाचन प्रांगणे सन्ति। एतस्मिन् चरणे 60,00,000 मतदातारः सिद्धाः सन्ति। तावत् राज्ये निष्पक्षं शान्तिपूर्णं च मतदानं भवेत्। एतदर्थं प्रशासनेन तत्र सुरक्षायाः व्यापकाः प्रबन्धाः उपकल्पिताः सन्ति। तत्रैव तमिलनाडु राज्ये अपि सकलेषु अपि 34,200 विधानसभासनेषु अपि अद्यैव मतदानं समाचरितं स्यात्। तत्र 23,400 प्रत्याशिनां राजनीतिक भविष्यस्य निर्णयं 73,05,कोटितः अपि अधिकमतदातारः कुर्युः। एतदालक्ष्य प्रशासनेन समुचिता सुरक्षाव्यवस्था समुपपादिता अस्ति। तत्र प्रतिक्षेत्रं सुरक्षाबलानि सिद्धानि दृश्यन्ते। पश्चिम बंगाल राज्ये अद्य एकत्र तु मतदानम् अनुष्ठितं स्यात्। अपरत्र तत्र एव विधानसभायाः द्वितीयचरणाय निर्वाचनप्रचारः अपि अद्य चरमस्तरं स्पृशेत्। अद्य तावत् राज्ये प्रधानमन्त्री नरेन्द्र मोदी प्रचारपरां यात्रां कुर्यात्। असौ तत्र निजसङ्कल्पसभां सम्बोधयेत्। सहैव असौ तत्र भव्यं मार्गप्रदर्शनम् अपि कुर्यात्। सहैव टीएमसी कांग्रेस इत्येते दले समेत्य वामपन्थीदलैः अपि यथाशक्ति तत्र राज्ये निर्वाचनप्रचारः क्रियते। त्रिदिनात्मिकीं यात्रामुद्दिश्य जर्मनी देशं गतः रक्षामन्त्री राजनाथ सिंहः गतदिने जर्मनी देशस्य रक्षामन्त्रिणा बोरिस पिस्टोरियस इत्येतेन समं कील स्थले TKMS इत्याख्यायाः जलान्तर्वर्ति पोतनिर्माणसुविधायाः निरीक्षणं कृतवान्।
राजनाथसिंहः कथितवान् यत् एषा निरीक्षणयात्रा अत्याधुनिकप्रविधिना अथ उन्नतनौसैनिकक्षमतायाः परिचयप्रदायिका अवर्तत, या हि खलु सामुद्रिकक्षेत्रेषु उभयोः देशयोः मध्ये सहयोगम् इतोपि सुदृढं करिष्यति। तत्रैव रक्षामन्त्री राजनाथसिंहः बर्लिन् नगरे जर्मनी देशस्य रक्षामन्त्रिणा बोरिस् पिस्टोरियस् इत्येतेन समं द्विपक्षीयां वार्तामपि कृतवान्। अत्रान्तरे उभौ अपि नेतारौ संयुक्तराष्ट्र शान्तिरक्षाप्रशिक्षणे सहयोगम् अथ रक्षौद्यौगिक प्रारूपपरं सन्धिपत्रं हस्ताक्षरितवन्तौ। सहैव जर्मनी देशस्य रक्षामन्त्री भारते एक्स तरंगाख्ये शक्त्यभ्यासे जर्मनी देशस्य वायुसेनायाः सहभागितां समालक्ष्य स्वागतं कृतवान्। अवधेयं यत् प्रवर्तमानवर्षे भारतं जर्मनी देशः च निज 25 वर्षात्मिक्याः रणनीतिकसहभागितायाः अथ 75 वर्षाणां राजनयिकसम्बन्धानाम् उत्सवं परिपालयतः। संस्कृतभाषायाः प्रचारप्रसारार्थं संलग्ना संस्कृतभारती इत्याख्या हि संस्था निखिले अपि देशे किं वा सम्पूर्णे विश्वे अहर्निशं कार्यं सम्पादयन्ती अस्ति। ध्यातव्यमस्ति यत् एतस्याः हि संस्थायाः प्रणवाख्यस्य नवदिल्लीस्थस्य केन्द्रीयकार्यालयस्य उद्घाटनं सद्यः एव जातम्। प्रणवनाम्नः केन्द्रीयकार्यालयस्य उद्घाटनस्य अनन्तरम् एतद् भवनस्य उद्देश्यवैशिष्ट्यविषययोः संस्कृतभारत्याः अखिलभारतीयप्रचारप्रमुखः श्रीश देवपुजारीः विशिष्य ज्ञापितवान्। सहैव प्रधानमन्त्रिणा नरेन्द्रमोदिना संस्कृतवाङ्मयरत्नानि सुभाषितानि माध्यमीकृत्य संस्कृतस्य प्रचारप्रसारः विशेषतया क्रियते इत्यपि तेन विमृष्टम्। अस्माकं सहयोगिना तावत् डॉक्टर नारायणदत्तमिश्रेण शीशदेवपुजारी वर्येण सह संवादः साधितः। पश्यन्तु तेन एव साधितम् एतं संस्कृतसंवादम्। अद्य अस्मत्समक्षं राजते श्रीशदेवपुजारीवर्यः। तेन सह जानीमः एतस्य भवनस्य किमस्ति वस्तुतः उद्देश्यं किं च अस्ति वैशिष्ट्यमिति। एतस्य भवनस्य वैशिष्ट्यम् इतः वयं सम्पूर्णविश्वे ये केऽपि संस्कृतम् इच्छन्ति तेभ्यः पाठयितुम् प्लेट्फार्म् निर्माणं करिष्यामः। तस्य निमित्तम् अस्माभिः सर्वविध उपकरणानि सज्जानि कर्तव्यानि सन्ति। अग्रे तस्मिन्नेव कर्मणि वयम् अग्रेसरः भविष्यामः। पाठयितुं प्राध्यापकाः शिक्षकाः तत्र उपलब्धाः भविष्यन्ति। तत्र भागद्वयं भविष्यति, भाषापाठनं शास्त्रपाठनं च। अतः एतत् कार्यं वेगेन गच्छेत् इति प्रयत्नाः भविष्यन्ति। अचिरादेव प्रधानमन्त्री नरेन्द्र मोदी अपि सुभाषितम् इत्यस्य तत्र उपस्थापनम् एक्स FB इत्यादिषु तत्र कुर्वन् अस्ति। भवान् अपि सुभाषितम् इति विशिष्टं पुस्तकं तत्र सङ्ग्रहभूतं तत्र भवान् अपि तत्र उपायनी कृतवान्। सुभाषितानां माध्यमेन संस्कृतस्य प्रगतिः तत्र उन्नतिः भवेत्। तत्र वस्तुतः एतस्य पृष्ठे भवतः तत्र मन्तव्यं किम्? मम मन्तव्यं सुभाषितानि अवगन्तुं बहु सरलानि, पुनः अर्थः अपि बहु स्पष्टः। अतः जीवनलक्ष्यं प्राप्यते। ये साम्प्रतं भौतिकजगति रमन्ति तेभ्यः जीवनलक्ष्यं दातव्यम्। अन्यथा केवलं खाओ पियो मजा करो इत्येव जीवनस्य लक्ष्यं भवति। तस्य अपेक्षया ते परोपकाराय स्वशरीरम् अर्पयन्तु इति निवेदनं भवति सुभाषितानां द्वारा। महोदयेन सर्वं विज्ञापितं यत् संस्कृतस्य सुस्थित्यै वस्तुतः सुभाषितानामपि विशेषप्रचारः अपेक्षितः। सहैव संस्कृतभारत्याः यानि कार्याणि विधीयमानानि सन्ति वस्तुतः तद्वारा विशेषतः अखिलभारते एव न प्रत्युत विश्वस्मिन् विश्वे संस्कृतस्य प्रचारः इतोपि द्रुतगतिकः स्यात्। तावत् अहं छायाङ्कनकारेण राहुल चोपड़ा इत्येतेन सह नारायणदत्तमिश्रः, संस्कृतभारती प्रणव भवनतः DD न्यूज़ इत्येतदर्थम्।
अनतिचिरमेव एयर इंडिया इत्येतेन हि भारतीय विमानसमवायेन केनडा देशस्य प्रमुखेण अल्पमूल्ययुक्तेन वेस्टजेट इत्याख्य विमानसमवायेन सह नूतनम् अन्तर्वर्ति सहभागित्वं घोषितमस्ति। द्वयोः विमानसमवाययोः सहभागित्वस्य एतस्य उद्देश्यं भारतस्य उत्तरामेरिका महाद्वीपक्षेत्रेण समं सम्पर्कसंवर्धनम् अस्ति। तावत् एतस्य सहभागितोद्देश्ययुतायाः सहमतेः अन्तर्गतं एयर इंडिया वेस्टजेट इत्येतयोः विमानसमवाययोः विमानेषु आरक्षणम् एकया एव चिटिकया भवितुमर्हति। एतेन यात्रिणः टोरंटो, वैंकूवर इत्यादिभ्यः प्रमुखनगरेभ्यः पश्चात् केनडा देशस्य उत्तरामेरिका महाद्वीपस्य च अन्यानि अनेक गन्तव्यस्थानानि यावत् इतोपि सहजतया प्राप्तुं शक्ष्यन्ति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः ईरान देशेन समं संघर्षावसानपरेषु प्रस्तावेषु ऐक्यमतस्य स्पष्ट प्रत्युत्तरस्य च आशां प्रकटितवान्। व्हाइट हाउस इत्यत्र भवने प्रेस सचिव पदासीना कैरोलिन लेविट इत्येषा प्रतिपादितवती यत् राष्ट्रपतिः ट्रम्प इत्येषः संघर्षविरामम् अभिलक्ष्य न कथमपि समयसीमां निर्धारितवान्। तावत् सैन्याक्रमणेषु प्रवर्तमाने संघर्षविरामावधौ संयुक्तराज्य अमेरिका देशस्य नौसैनिकनियन्त्रणम् आर्थिका पीडनपरा रणनीतिः तथैव प्रवर्तयिष्येते। संयुक्त राष्ट्र महासचिवः एंटोनियो गुटेरेस इत्यसौ संयुक्त राज्य अमेरिका देशस्य संघर्षविरामावधिवर्धनरूपस्य निर्णयस्य स्वागतं विहितवान्। तेन उक्तं यत् एतेन पश्चिमैष्या क्षेत्रे संघर्षस्थितिः क्षीणतरा स्यात् या कूटनीत्यर्थं सम्यक् परिस्थितिं निर्मीयात्। संयुक्त राष्ट्र प्रवक्ता स्टीफन दुजारिक इत्यसौ अपि एतस्मिन् विषये न्यरूपयत् यत् सर्वे अपि पक्षाः एतस्य स्वावसरस्य लाभं गृह्णीयुः अथ संवादस्य माध्यमेन स्थायि समाधान दिशि च अग्रे गच्छेयुः। तावत् संयुक्त राष्ट्र पक्षतः सचिन्तितम् एतत् अपि उक्तं यत् स्ट्रेट ऑफ होर्मुज़ इत्यत्र सततं जायमानायाः बाधायाः कारणात् जगति तैलवातीन्धनोर्वरकसम्बद्धः दुष्प्रभावः अनुभूयमानः अस्ति इति। उत्तर प्रदेश, बिहार, झारखंड, मध्य प्रदेश राज्येषु अद्य निदाघलहर्याः संभावना अस्ति। ऋतुविज्ञान विभागेन कथितं यत् दिल्ली, हरियाणा, चंडीगढ़, ओडिशा इत्येतेषु क्षेत्रेषु आगामि कतिपय दिनानि यावत् ग्रीष्मसमन्विता रात्रिः भविष्यति। एतेन सहैव एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।